ನಿಮ್ಮದೇ ಆದ ನಾಗವೇ ಮಹಾಮಾಯಾ ಚಾನಲಿಗೆ ನಿಮಗೆ ಸ್ವಾಗತ. ನಾವು ನಮ್ಮ ಸುರಕ್ಷತೆಗಾಗಿ ಹಲವಾರು ಕೆಲಸಗಳನ್ನು ಮಾಡುತ್ತೇವೆ. ಅದು ಆಧ್ಯಾತ್ಮಿಕವಾಗಿರಬಹುದು ಅಥವಾ ಭೌತಿಕವಾಗಿರಬಹುದು. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಆಧ್ಯಾತ್ಮಿಕ ರಕ್ಷಣೆಯನ್ನು ಕೊಡುವ ಶ್ರೀ ಸೂರ್ಯ ಕವಚ ಮಂತ್ರವನ್ನು ಶ್ರವಣ ಮಾಡೋಣ. ಈ ಮಂತ್ರವನ್ನು ದೇವತೆಗಳ ಗುರುಗಳಾದ ಗುರು ಬೃಹಸ್ಪತಿಗಳು ಬರೆದಿರುವುದು. ಬ್ರಹ್ಮವೈವರ್ತ ಮಹಾಪುರಾಣದಲ್ಲಿ ಸಿಗುವ ಈ ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದರೆ ಮಾನಸಿಕ ಹಾಗೂ ಶಾರೀರಿಕ ರೋಗಗಳಿಂದ ತಕ್ಷಣ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಇದನ್ನೇ ಮಂತ್ರದಲ್ಲಿ ಸದ್ಯೋ ರೋಗಹರಂ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಭೀತಿ ಅಂದರೆ ಭಯವು ದೂರವಾಗುತ್ತದೆ, ಸರ್ವ ಪಾಪ ನಾಶವಾಗುತ್ತದೆ, ದೇಹದ ಎಲ್ಲ ಅಂಗಾಂಗಗಳಿಗೆ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಚಕ್ಷುಗಳಿಗೆ ಅಂದರೆ ಕಣ್ಣುಗಳಿಗೆ ರಕ್ಷಣೆ ದೊರೆಯುತ್ತದೆ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವಾಗ ಕೈಗಳಲ್ಲಿ ಈ ಮುದ್ರೆಯನ್ನು ಹಿಡಿದುಕೊಳ್ಳಿ. ಮಂತ್ರವನ್ನು ಕಣ್ಣು ಮುಚ್ಚಿ ಕೇಳಿ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ ಯಥಾ ದೃಷ್ಟ್ವಾ ವೈನತೇಯಂ ಪಲಾಯಂತೆ ಭುಜಂಗಮಾಃ ಸದ್ಯೋ ರೋಗಹರಂ ಸಾರಂ ಸರ್ವಪಾಪ ಪ್ರಣಾಶನಂ. ಕವಚಂ ಬಿಭ್ರತೋ ವ್ಯಾಧಿರ್ನ ಬಿಯಾಯಾತಿ ಸನ್ನಿಧಿಂ। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं। सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं। सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं। सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं। कवचं बिभ्रतो व्याधिर्न बियायाति सन्निधिं। यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः। सद्यो रोगहरं सारं सर्वपापप्रणाशनं।